द्वितीय स्कंदः अथ नवमोऽध्यायः 9th chapter श्लोक 1 श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच आत्ममायावृते राजन् परस्यानुभवात्मनः आत्ममायामृते राजन् परस्यानुभवात्मनः आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा श्रीशुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूप इव भाति मायया बहुरूपया रममाणो गुणेश्वस्य ममाहमिति मन्यते यर्हि वाहमहिन्निस्मे परस्मिन् कालमाययोः यद्गिवाहमयं निस्वे परस्मिन् कालमाययोः यद्गिवाहमयं निस्वे परस्मिन् कालमाययोः रमेत कथसम्मोहः त्यक्त्वोदास्ते तदोभयम् रमेण गजसम्मोगः त्यक्त्वोदास्ते तदोभयौ रमेत गजमस्मोहः त्यक्त्वोदास्ते तदोभयम् यर्गिवाहमयं निस्वे परस्मिन् कालमाययोः रमेण गजसम्मोगः त्यक्त्वोदास्ते तदोभयौ आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवानृतम् ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रताधृतः स आदिदेवो जगतां परो गुरुः स आदिदेवो जगदां परो गुरुः स आदिदेवो जगदां परो गुरुः स्वदिष्ट्यमास्थाय ससृक्षैक्षत स्वदिष्टमास्ताय विसृक्षैक्षद मायास्ताय स्वदिष्ट्यमास्थाय स्वदिष्टमास्ताय ससृक्षैक्षत सिसृक्षैक्षद स्वदिष्ण्यमास्ताय सिसृक्षैक्षद तां नाद्य गच्छदृशमत्र सम्मताम् तां नात्य गच्छदृशमन्त्रसम्मताम् तां नात्य गच्छदृशमन्त्रसम्पदाम् प्रपञ्च निर्माण विधिर्यया भवेत् प्रपंच निर्माण विदिर्यया भवेत् प्रपंच निर्माण विदिर्यया भवेत् स आदिदेवो जगदां परो गुरुः स्वदिष्ण्यमास्ताय सिसृक्षैक्षद तां नात्य गच्छदृशमन्त्रसम्पदाम् प्रपंच निर्माण विदिर्यया भवेत् सचिन्तयन् द्वयक्षरमेकदाम्बसी
विपाशृणोद्विर्गतितं वचो विभुः स्पर्शेषु यत् षोडशमेकविंशम् निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्त्रदिदृक्षया दिशो निशम्य तत्वक्त्रदिदृक्षया दिशो निशम्य तत्वक्त्रदिदृक्षया दिशो विलोक्य तत्रान्यदपश्यमानः विलोक्य तत्रान्यदपश्यमानः विलोक्य तत्रान्यदपश्यमानः स्वदिष्ट्यमास्थाय विमृश्य तद्धितम् स्वदिष्ट्यमास्ताय विमृश्य तत्तिदम् स्वदिष्टमास्ताय विमृश्य तत्तिदम् तपस्युपादिष्ट इव दधे मनः तपस्युपादिष्ट इव दधे मनः तपस्युपादिष्ट इव दधे मनः निशम्य वक्त्रति दृक्षया दिशो विलोक्य तत्रान्यदपश्यमानः स्वदिष्ट्यमास्ताय विमृश्य तत्तिदम् तपस्युपादिष्ट इव दधे मनः दिव्यं सहस्राब्धममोघदर्शनः नीलात्मा विचितो भयेन्द्रियः अतप्य तस्माखिल लोकतापनम् तपस्तपीयान् तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः तस्मै स्वलोकं भगवान् सभाजितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न यत्परम् संदर्शयामास परं न यत्परम् संदर्शयामास परं न यत्परम् व्यपेत संक्लेश विमोह साध्वसम् व्यपेद संक्लेश विमोह सात्वसम् व्यपेद संक्लेश विमोह सात्वसम् स्वदृष्टवद्भिर्विबुधैरभिष्टुतम् स्वदृष्ट्यवद्भिर्विबुधैरभिष्टुतम् तस्मै स्वलोकं भगवान् सभाजितः संदर्शयामास परं न यत्परम् व्यपेद संक्लेश विमोह सात्वसम् स्वदृष्टवद्भिर्विबुधैरभिष्टुतम् प्रवर्तते यत्र रजस्तमस्तयोः सत्त्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेः
अनुव्रता यत्र सुरासुरार्चिताः श्री हरये नमः। जीवन स्मरणं गोविंद राधे कृष्णा।